वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे वागीशाद्यास्तु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याश्चस्तन्नमामि गजाननं शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओं नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदायकर्तृभ्यो ऋषिभ्यो महद्भ्यो मुनिभ्यो गुरुभ्यः। निन्न वान्तोयि प्रत्यये अने सूत्रं చెప్పాం। यकारादौ प्रत्यये परे ओदौतोः औ आव इत्येतौ आदेशौ स्तः। यकारादौ प्रत्यये परे कव्यं गोपयसोर्यत् इत्यनेन विकारार्थे गोः विकारः इत्यर्थे षष्ठ्यन्तात् गोः इति षष्ठ्यन्तात् यत्प्रत्ययः भवति। तत्र प्रक्रिया पद्धतिः एवं भवति। गोः गोशब्दात् षष्ठी एकवचनं ङस् प्रत्ययः गो ङस् ततः यत् प्रत्ययः गो ङस् या। एवं यदा तद्धित प्रत्ययः कृतः तदा तद्धितान्तत्वात् समुदायस्य प्रातिपदिक संज्ञा भवति। कृत्तद्धित समासाश्च इति सूत्रं वर्तते। तत् शब्दाधिकारे अनन्तरं संधि प्रकरण अनन्तरं शब्दाधिकारे आगच्छति प्रातिपदिक संज्ञा इति वदन्ति। कृत्तद्धित समासाश्च कृदन्तः तद्धितान्तः समासश्च प्रातिपदिक संज्ञाः स्युः। अतः अत्र समुदायस्य गो ङस् या इति समुदायस्य प्रातिपदिक संज्ञा भवति। तत्र मध्ये विद्यमानस्य ङस् प्रत्ययस्य सुपोधातु प्रातिपदिकयोः इति अन्यत् सूत्रं वर्तते। धातु प्रातिपदिक अवयवस्य सुपः लोपः स्यात् इति तस्य अर्थः। धातु प्रातिपदिक अवयवस्य सुपः लोपः स्यात्। अत्र समुदायस्य प्रातिपदिक संज्ञा वर्तते। अतः तद् अवयवस्य अवयवो नाम भागः तद् अवयवस्य सुप्रत्ययस्य ङस् इत्यस्य लोपः भवति। लोपे सति गो या। इदानीम् ओकारस्य यकारादौ प्रत्यये परे वान्तोयि प्रत्यये इत्यनेन अवादेशः आगतः। गव् या गव्या अनन्तरं सुप्रत्यये गव्यम् इति रूपं भवति। एवमेव नावा तार्यं नाव्यं नावा नौ शब्दात् तृतीया एकवचनं नावा तार्यं तरणीयम् इत्यर्थे यत् प्रत्ययः नौ आ तृतीया एकवचन प्रत्ययः टा ताभ्यां भिस् टा इति प्रत्ययः नौ आ या। अत्रापि एवमेव पूर्वं यथा उक्तं तथा समुदायस्य प्रातिपदिक संज्ञा प्रातिपदिक अवयवस्य सुपः लोपः नौ या। औकारस्य यकारादौ प्रत्यये परे आवादेशः आगतः। नाव् या नाव्या अनन्तरं सुप्रत्ययः नाव्यम्। एवमेव
गव्यूतिः इत्यत्र गोयूतिः तत्र ऊति यूति जूति साति हेति इत्यादि सूत्रं वर्तते। तेन सूत्रेण यूति इति शब्दः उक्तः। तत्रापि यूति शब्दे परे गोर्यूतौ छन्दसि उपसंख्यानम् इति वैदिकभाषायां यूति शब्दे परे गोशब्दस्य अवादेशः भवति। एवम् अध्वपरिमाणे च नाम अध्वपरिमाणः मार्गस्य परिमाणः तदर्थे अपि यूति शब्दे परे गोशब्दस्य अवादेशः। अतः गो यूति इति स्थिते गो इत्यत्र ओकारस्य अवादेशः गव् यूति गव्यूति सुप् गव्यूतिः। एवं स्थिते अत्र किमभवतु लोपस्याकल्यस्य इति सूत्रम् आगच्छति। अद्य पाठे आगच्छति लोपः शाकल्यस्य तत्र अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः वा स्यात् अशिपरे इति। अशिपरे अत्र या इति प्रत्ययः वर्तते यत् प्रत्ययः तत्र यकारः अश् यूतिः तत्र यकारः अश्। अतः अशिपरे अवर्णपूर्वयोः पदान्तयोः यवयोः लोपः। अत्र गव् नाव् इत्यत्र अन्ते वकारः वर्तते। वकारात् पूर्वम् अकारः वर्तते। एवं रीत्या तत्र गो इति पदं तत्र प्रत्ययः लुप्तः तथापि गो इति पदम्। अतः तत्र विद्यमानस्य वकारस्य पदान्तवकारत्वं वर्तते। अतः अवर्णपूर्व पदान्तवकारः अत्र विद्यमानः वकारः तस्य लोपस्याकल्यस्य इति सूत्रेण लोपः आगच्छति। एवं लोपे प्राप्ते किम् उक्तवान् वान्तः इत्यत्र वान्तो इ प्रत्यये इति सूत्रे वान्तः इत्यत्र वकारात् पूर्वं वकारः एकः वकारः स्थापनीयः अर्थात् व वान्तः। एवं गोर्यूतौ छन्दस्युपसंख्यानं तत्रापि छन्दसि इत्यत्र चकारात् पूर्वं वकारः स्थापनीयः व छन्दसि। तत्र अस्ति इति चिन्त्यताम्। तस्य विद्यमानस्य वकारस्य लोपो व्योर्वलि इति सूत्रेण लोपः आगच्छति। अतः वकारः न दृश्यते। एवं वकारस्य प्रश्लेषेण किं प्रयोजनम् इति चेत् वकारान्तः वकारान्तः नाम वान्तः वान्तः एव भवति इति तात्पर्यम्। नाम वान्तादेशः सदा वान्तत्वेनैव भवति। यदा वकारस्य लोपः भवति चेत् तदानीं वान्तत्वं न सिद्ध्यति। अतः वकारप्रश्लेषेण किं सूचयति इति चेत् अत्र वान्तादेशः सर्वदा वान्तत्वेन भवति अर्थात् वकारस्य लोपः न भवति इति तात्पर्यम्। एवं तत्र उक्तम्। अनन्तरम् अद्य एकं सूत्रम् एतत् सम्बन्धि एव अन्यत् सूत्रं वदति धातोस्तन्निमित्तस्यैव इति। पश्यन्तु धातोः तन्निमित्तस्य एव धातो इतः पूर्वं वान्तो इ प्रत्यये इति सूत्रं वर्तते खलु तदत्र अनुवर्तते। तत्र अर्थः कः यकारादौ प्रत्यये परे ओदौतोः औ आव् इति एतौ स्तः इति।
अत्रापि तदेव सूत्रम् अत्र अनुवर्तते। अतः यकारादौ प्रत्यये परे अत्र धातोः ओदौतोः धातु संबंधी ओकार औकारयोः औ आव् इति आदेशौ स्तः। अपि च विशेषः अत्र वर्तते तन्निमित्तस्य नाम धातु अवयवभूतस्य अथवा धातु संबंधिनः ओकार औकारयोः औ आव् इति आदेशौ वदति। परन्तु अयम् ओकारः अथवा औकारः वा तन्निमित्तः भवेत्। तन्निमित्तः नाम तत् अथवा सः निमित्तं यस्य सः तन्निमित्तः। सः नाम यकारादि प्रत्यये परे खलु उक्तम् अवादेशः। अतः सः नाम यकारादि प्रत्ययः निमित्तं यस्य ओकारस्य अथवा औकारस्य भवति तत्रैव अयम् अवादेशः आवादेशः वा भवति इति अर्थः। अत्रापि यकारादौ प्रत्यये परे ओकार औकारयोः औ आव् इति आदेशौ स्तः इत्येव अत्रापि अर्थः। परन्तु अत्र विशेषद्वयमुक्तम्। ओकारः औकारश्च धातोः सम्बन्धिनौ भवेताम्। नाम धातोः धात्ववयवस्य अथवा धातु संबंधिनः षष्ठी धातु संबंधिनः ओकारस्य एवं धातु संबंधिनः औकारस्य इति एकः विशेषः। अनन्तरं तन्निमित्तस्य एव तन्निमित्तस्य इत्यत्र अर्थः यकारादि प्रत्यय निमित्तस्य इत्यर्थः। सः निमित्तं यस्य सः तन्निमित्तः तस्य तन्निमित्तस्य इति विग्रहवाक्यं। सः नाम यकारादि प्रत्ययः। यकारादि प्रत्ययः निमित्तं यस्य ओकारस्य तदानीं सः ओकारः तन्निमित्तः ओकारः भवति। एवमेव यकारादि प्रत्ययः यस्य औकारस्य निमित्तं तदानीं सः औकारः तन्निमित्तः औकारः भवति। एवं यकारादि प्रत्यय निमित्तस्य धातु संबंधिनः ओकारस्य औकारस्य च यकारादौ प्रत्यये परे औ आव् इति एतौ आदेशौ स्तः इति अस्य सूत्रस्य अर्थः। यकारादि प्रत्यय निमित्तस्य धातु संबंधिनः ओकारस्य औकारस्य च औ आव् इति एतौ आदेशौ स्तः यकारादौ प्रत्यये परे। अस्य सूत्रस्य अभावे पूर्वसूत्रेणैव अत्रापि ओकारस्य अवादेशः औकारस्य आवादेशः अत्रापि भवेत्। कुतः? ओकारस्य यकारादौ प्रत्यये परे अवादेशः इत्युक्तम्। अत्र उदाहरणं पश्यन्तु। लव्यम् इति रूपम् उदाहरणं। लव्यम् इत्यत्र लू इति धातुः तस्मात् या इति प्रत्ययः अचोयत् इति सूत्रं वर्तते कृदन्तेषु आगच्छति। अतः अजन्तात् धातोः यत् स्यात्। अतः लू इति अजन्त धातुः अच् अन्ते यस्य सः अजन्तः। लू इत्यत्र ऊकारः अन्ते वर्तते अतः लू इति धातुः अजन्त धातुः तस्मात् या इति प्रत्ययः। अनन्तरं लू इत्यत्र ऊकारस्य गुणः भवति लो या। अत्र गुणः सार्वधातुकार्धधातुकयोः इति सूत्रं वर्तते। तिङन्ते आगच्छति तिङ् प्रक्रिया। सार्वधातुक आर्धधातुकयोः नाम सार्वधातुके आर्धधातुके च
परतः इगन्तस्य अङ्गस्य धातोः गुणः स्यात् इति तस्य अर्थः। अतः लू इत्यत्र ऊकारः इक्, अतः लू इति इगन्तः धातुः। या इति आर्धधातुकप्रत्ययः, सार्वधातुक आर्धधातुक विभागः, तत्र तिङ् प्रकरणे सः विभागः आगच्छति। इदानीं मास्तु केवलम् आर्धधातुकप्रत्ययः इत्येतावन्मात्रम् अलम्। इतोपि अधिकतया विवरणं कर्तुं शक्यते, परन्तु अत्र एतावत् अलम्। अतः या इति आर्धधातुकप्रत्ययः, तस्मिन् परे लू इत्यत्र ऊकारस्य गुणः अस्ति, गुणः भवति। तदानीं लो या, लो इति ओकारः अस्ति, या इति यकारादिप्रत्ययः अस्ति। अतः वान्तोजि प्रत्यये इति सूत्रेणैव अत्रापि यकारादौ प्रत्यये परे ओकारस्य अवादेशः इति चेत् तेनैव सूत्रेण अत्र अवादेशः सिद्ध्यति, लव्यम् इति रूपं सिद्ध्यति। एवमेव अवश्यलाव्यं, तत्र अवश्य शब्दपूर्वक लू धातुः, तस्मात् तत्र अण्यत् इति प्रत्ययः। अत्र लू इत्यत्र ऊकारस्य ओरावश्यके उकारस्य वृद्धिः भवति। अतः लू इत्यत्र ऊकारस्य वृद्धिः, वृद्धिः औकारः, गुणः ओकारः। उकार लू इत्यत्र ऊकारः अस्ति, ऊकारस्य गुणः ओकारः इतः पूर्वम् उक्तम्। इदानीम् ऊकारस्य वृद्धिः औकारः। अतः लौ या, लौ या, औकारस्य यकारादौ प्रत्यये परे आवादेशः। लाव् या, लाव्या, अवश्य लाव्यम्। एवं रीत्या लव्यम् अवश्यलाव्यम् इति उभयत्रापि वान्तोजि प्रत्यये इत्यनेनैव अवादेशः आवादेशश्च सिद्धः भवति। तर्हि किमर्थम् एतत् सूत्रम् इति चेत् एतत् सूत्रं नियमार्थम्। नियमसूत्रमिति कश्चन विभागः वर्तते। संज्ञा च परिभाषा च विधिः नियम एव च अतिदेशो अधिकारश्च षड्विधं सूत्रलक्षणम् इति वदन्ति। नाम षड्विध सूत्राणि सन्ति अष्टाध्याय्यां। संज्ञासूत्राणि इतः पूर्वम् अस्माकं परिचितानि संज्ञाप्रकरणे। एवं परिभाषासूत्राणि, परिभाषाप्रकरणे परिभाषासूत्राणि परिचितानि। विधिः, विधिसूत्राणि, इको एणचि वान्तो हि प्रत्यये, एतादृशसूत्राणि विधिसूत्राणि। एवं अतिदेशः, नियमः अन्ते वदामि। अतिदेशः, अतिदेशसूत्रं नाम एकस्मिन् अन्यस्य धर्मस्य आरोपः, सः अतिदेशः। स्थानिवत् आदेशः इत्युक्तम्। आदेशः, आदेशे स्थानिधर्मः आरोप्यते, आदेशः स्थानिवत् भवति इत्युच्यते। अतः तत्सूत्रम् अतिदेशसूत्रम्। नाम एकस्मिन् अन्यधर्म आरोपः, अत्र आदेशे स्थानिधर्म आरोपः भवति। स्थानिवदादेशो अनल्विधौ अचः परस्मिन् पूर्वविधौ, एतत् सूत्रद्वयमपि अतिदेशसूत्रम्। एवम् अधिकारः अयमपि गतः, पूर्वत्रासिद्धम् अधिकारोऽयम् इत्युक्तम्। एवं रीत्या इतः पूर्वमपि उपसर्गाः क्रियायोगे गतिश्च तत्र प्राग्रीश्वरान्निपाताः इत्यधिकृत्य इत्युक्तम्। एवम् एतादृशसूत्राणि
अधिकारसूत्राणि। अनन्तरम् इदानीं संज्ञा, परिभाषा, विधि, अतिदेश, अधिकार एतानि सूत्राणि इतः पूर्वमेव परिचितानि। इदानीम् अत्र नियमसूत्रस्य परिचयः। नियमः नाम कः इति चेत् सिद्धे सति आरभ्यमाणो विधिः नियमाय भवति। सिद्धे सति नाम पूर्वसूत्रेण कार्ये सिद्धे सति पुनः यत् सूत्रम् आरभ्यते सः विधिः नियमाय भवति। तत् सूत्रं नियमसूत्रं भवति। अत्र लव्यम् अवश्यलाव्यम् इत्यत्र ओकार औकारयोः औ आव् इति एतौ आदेशौ वान्तो इ प्रत्यये इत्यनेनैव सिद्धौ। यद्यपि सिद्धौ तथापि अत्र पुनः सूत्र उच्यते। किमुच्यते? ओकार औकारयोः। तत्र विशेषः उक्तः। धातोः ओकार औकारयोः, धातु संबंधिनोः ओकार औकारयोः औ आव् इति आदेशौ स्तः। अपि च अन्यः विशेषः तन्निमित्तस्य नाम यकारादि प्रत्यय निमित्तकस्य धातु संबंधिनः ओकारस्य औकारस्य च औ आव् इति एतौ आदेशौ स्तः इत्युक्तः। तथा च किं भवति? यदि धातु संबंधिनः यदि धातु संबंधिनः ओकार औकारयोः औ आव् इति आदेशौ कर्तुम् इच्छामः तदानीं तौ ओकार औकारौ यकारादि प्रत्यय निमित्तौ भवेत्। अवश्यं यकारादि प्रत्यय निमित्तौ भवेताम्। नाम यकारादि प्रत्यय निमित्तकस्य धातु संबंधिनः ओकारस्य औकारस्य एव औ आव् इति आदेशौ स्तः। यदि यकारादि प्रत्यय निमित्तं न भवति तदानीं तत्र ओकारः वर्ततां, यकारादि प्रत्ययः परकत्वेन वर्ततां, तथापि तत्र अवादेशः न भवति। इदानीम् अत्र पश्यन्तु, इतः पूर्वं मया तत्र किञ्चिदत्र इदानीम् एतत् स्थापयित्वा अन्यं दर्शयामि। तत्र पश्यन्तु, लव्यम् इत्युक्तं। तत्र लू धातुः, या इति प्रत्ययः, लू धातुः या इति प्रत्ययः,
यकार प्रत्ययः यकारादिः अयं प्रत्ययः या इति प्रत्ययः आर्धधातुक प्रत्ययः इत्युक्तम्। आर्धधातुक प्रत्यये परे धातोः इकः ऊकारः इक् तस्य गुणः भवति। तथा च लो या। इदानीं यकारादि प्रत्ययः वर्तते। यकारादौ प्रत्यये परे ओकारस्य अवादेशः वान्तो हि प्रत्यये इत्यनेनैव सिद्ध्यति इत्युक्तम्। परन्तु अत्र धातोस्तन्निमित्तस्यैव इति सूत्रेण किमुच्यते? धातोः ओकारस्य यदि अवादेशं कर्तुम् इच्छन्ति तदा यकारादिप्रत्ययनिमित्तस्य धातुसम्बन्धिनः ओकारस्यैव अवादेशः इत्युक्तम्। तथा वचने किं प्रयोजनम् इति चेत् अन्यत् अनन्तरं ज्ञायते। इदानीं यकारप्रत्यये परे यत् इति प्रत्ययः आर्धधातुकः। अतः आर्धधातुके प्रत्यये परे लू इत्यत्र ऊकारस्य गुणः आगतः। अतः धातुसम्बन्धिनः ओकारस्य यकारादिप्रत्ययनिमित्तकत्वम् आगतम्। नाम यदि यकारादिप्रत्ययः अत्र या इति प्रत्ययः नास्ति चेत् अत्र गुणः न भवति। अतः ओकारस्य निमित्तं या इति प्रत्ययः। अतः यकारादिप्रत्ययनिमित्तकस्य धातुसम्बन्धिनः ओकारस्य इति चेत् अत्र विद्यमानः ओकारः यकारादिप्रत्ययनिमित्तकः धातुसम्बन्धिनः ओकारः। अतः एतादृशस्य ओकारस्य यकारादौ प्रत्यये परे औ इति आदेशः आगतम्। अतः लव् या लव्यम् अनैपेन एवम्। इदानीम् अन्यत् वदति तन्निमित्तस्यैव किम् ओयते औयता इति। अवश्यलाव्यमिति एवमेव रीत्या भवति। तत्रापि विशेषः एवमेव भवति। तदपि एकवारम् अवश्य लाव्यं नाम अत्रापि अवश्य लू इति अनन्तरं या इति प्रत्ययः। लू इत्यत्र ऊकारस्य अत्र ऊर्ध्वः भवति लौ या। औकारस्य आवादेशः लाव् या लाव्यम्। अत्रापि औकारस्य आव् औकारः कथमागतः इति चेत् अत्र यप्रत्ययनिमित्तकत्वेन अत्र ऊकारस्य वृद्धिः आगतः। अतः औकारः यकारादिप्रत्ययनिमित्तकः भवति। अतः औकारस्य आवादेशे लाव्यम् इति आगतम्। अनन्तरं प्रत्युदाहरणमिति वदन्ति। यदा सूत्रस्य उदाहरणं न भवति तदानीं प्रत्युदाहरणमिति वदन्ति। अत्र किम् उच्यते? ओयते इति दत्तम्। ओयते इति रूपं कथं भवति इति चेत् वे वेयि तन्तुसन्ताने इति धातुः। वे धातुः तन्तुसन्तानं नाम నేత బట్టలు నేయడం వే అనే ధాతువుకి అర్థం. వే ఇతి ధాతోః కర్మణి లట్ कर्मणि कर्मार्थे लट् यदा कर्मार्थक प्रत्ययः भवति तदानीम् आत्मनेपदं भवति. अतः लट् स्थाने आत्मनेपदं ते इति ता तां च था सा तां त्वम् इड्वहिमहिङ् इति आत्मनेपद प्रत्ययाः. तिप्तस्जि सिप्तस्था मिब्वस्मस् एते परस्मैपद प्रत्ययाः. ता आतां च था सा तां त्वम् इड्वहि महिङ् इति एते आत्मनेपद प्रत्ययाः.
अतः ता इति आत्मनेपदप्रत्ययः अनन्तरं ता इत्यत्र अकारस्य एकारः आगच्छति ते प्रियधते सेवते लभते इत्यादिकम् उदाहरणानि एवं रीत्या अत्रापि अत्र लट् कर्मणि लट् कर्मणि अथवा भावे वा यदा लट् भवति तदानीम् आत्मनेपदं भवति अतः ते इति प्रथमैकवचने ते वे ते वे ते मध्ये सार्वधातुके यक् इति या इति प्रत्ययः आगच्छति यक् यक् इत्यत्र ककारः इति संज्ञकः यदा ककारः इति संज्ञकः भवति तदानीं वचस्वपि यजानीनां किति इति वकारस्य सम्प्रसारणं भवति वकारस्य सम्प्रसारणं नाम किम् इति चेत् यणादेशस्य व्यतिरेकः यणादेशः कथम् इ उ रु लु एतेषाम् इ उ र ल इति एते आदेशाः भवन्ति तदानीं यणादेशः इति वदामि नाम इकः स्थाने यण् यणादेशः सम्प्रसारणं नाम यणः स्थाने इक् तत् सम्प्रसारणं नाम यकारस्य सम्प्रसारणम् इकारः वकारस्य सम्प्रसारणम् उकारः एवं रेफस्य सम्प्रसारणं ऋकारः लकारस्य सम्प्रसारणम् अलुकारः एवं रीत्या इग्यणः सम्प्रसारणम् इति सूत्रं वर्तते यणः स्थाने इक् सम्प्रसारणं भवति इकः स्थाने यण् यणादेशः भवति तथा अत्र किं भवति वकारस्य सम्प्रसारणं नाम वकारस्थाने उकारः अनन्तरं किमस्ति वकार एकार इति वदति खलु अतः एकारः अनन्तरं या अनन्तरं ते एवं उ ए या ते एवं वर्तते सम्प्रसारण अनन्तरं सम्प्रसारणाच्च इति सूत्रेण उकार एकारयोः पूर्वरूपम् आगच्छति नाम उकारस्य एकारस्य च स्थाने उकारः पूर्वरूपम् उकारः एव आगच्छति उ या ते अनन्तरम् उकारस्य अकृत्सार्वधातुकयोर्दीर्घः इति उकारस्य दीर्घः आगच्छति अतः ऊयते ऊयते इदानीम् अत्र आ इति उपसर्गः आ इति उपसर्गस्य योजना आ ऊ या ते आ प्लस उ किं भवति आ प्लस उ अत्र आ प्लस उ ओ भवति ओ या ते इदानीं पश्यतु अत्र या इति यकारादिप्रत्ययः अस्ति दृश्यते खलु या इति यकारादिप्रत्ययः अस्ति ततः पूर्वम् ओकारः अस्ति वान्तो हि प्रत्यये इत्यत्र किमुक्तं यकारादौ प्रत्यये परे ओकारस्य अवादेशः इत्युक्तं तेन सूत्रेण अत्र यकारादिप्रत्ययः वर्तते ततः पूर्वम् ओकारः अस्ति अतः ओकारस्य स्थाने अवादेशः भवेत् तत् निवारणार्थम् इदं सूत्रमुक्तम् अत्र सूत्रे किमुक्तं यकारादिप्रत्ययनिमित्तस्यैव धातुसम्बन्धिनः ओकारस्य अवादेशः स्यात् यदि ओकारः यकारादिप्रत्ययनिमित्तकः न भवति तदानीम् अवादेशः न भवति इति तात्पर्यम् नीमसूत्रस्य अर्थः कः तादृशे ओकारस्यैव अवादेशः इत्युक्तत्वात् इतरस्य अन्यस्य ओकारस्य अवादेशः न भवति इति तात्पर्यम्
अतः अत्र किमभवत्? अयम् ओकारः कथं जातः? आ उ इति अनयोः आद्गुणः इति सन्धिवशेन आ उ इत्यनयोः सन्धिवशेन ओकारः आगतः। नाम यकारप्रत्यय परकत्वेन ऊकारस्य ओकारः न आगतः। अतः अत्र विद्यमानः ओकारः यकारादिप्रत्यय निमित्तकः न। अतः अत्र ओकारस्य अवादेशः न भवति। नाम यत्र यकारादिप्रत्यय निमित्तकः धातुसम्बन्धिनः ओकारः वा औकारः भवति तत्रैव औ आव् इति आदेशौ स्तः। यत्र यकारादिप्रत्यय निमित्तकः ओकारः वा औकारः न भवति तत्र औ आव् इति आदेशौ न भवतः इति तात्पर्यम्। नाम अनेन सूत्रेण नूतनतया विधानं न भवति, आगतस्य विधेः निषेधः जातः। सामान्यतः वान्तोयि प्रत्यये इत्यनेनैव अत्रापि ओकारस्य औकारस्य च औ आव् इति आदेशौ सिद्धौ भवतः। परन्तु यकारादिप्रत्यय निमित्तकस्यैव इति नियमः क्रियते। एवकारः अवधारणार्थकः, निश्चयार्थकः। नाम यदि भवन्तः धातोः ओकारस्य औकारस्य च औ आव् इति आदेशौ कर्तुम् इच्छन्ति, यदि इच्छन्ति तर्हि सः ओकारः अथवा औकारः वा यकारादिप्रत्यय निमित्तकः एव भवेत्। तदानीमेव ओकार औकारयोः औ आव् इति आदेशौ स्तः। नो चेत् औ आव् इति आदेशौ न भवतः इति तात्पर्यम्। अतः नियमसूत्रस्य मुखद्वयं भवति, विधिमुखं निषेधमुखम् इति। नाम विधिमुखं नियमेन यत्र कुत्रापि यदि विधिः कार्यं सिद्ध्यति तदानीं विधिमुखम् इति वदामः। यत्र कुत्रापि नियमेन कार्यस्य निषेधः सिद्ध्यति तदानीं निषेधमुखम् इति वदामः। अत्र लव्यम् अवश्यलाव्यम् इत्यत्र पूर्वसूत्रेणैव औ आवौ औ आव् इति आदेशौ सिद्धौ भवतः। अतः नूतनतया विधिः अत्र नास्ति, पूर्वसूत्रेणैव सिद्धौ, तदेव अत्रापि आगच्छति। नूतनतया किमुक्तम्? ओयते औयत इत्यत्र औ आव् इति आदेशौ न भवतः इत्युक्तम्। अतः इदं सूत्रं निषेधमुखं सूत्रं भवति। नाम अनेन सूत्रेण ओयते औयत इत्यत्र औ आव् इति आदेशः निषिध्यते। एवम् अवश्य औयत इत्यत्रापि एवं प्रक्रिया भवति, तदपि वदामि। तत्र औयत खलु?
औयता औयता इति रूपं कथं भवति इति चेत् अत्रापि वे धातुः अत्र लङ् अनद्यतनभूते लङ् आत्मनेपदिनः लङि यधते ऐधता लभते अलभता सेवते असेवता एवं रीत्या भवति अतः लङ् स्थाने प्रथमपुरुष एकवचने तप्रत्ययः वे ता अत्रापि सार्वधातुके यक् इति या इति प्रत्ययः यक् प्रत्ययस्य कित्वात् वे इत्यत्रवकारस्य सम्प्रसारणं सम्प्रसारणे उ ए या ता ऊये इत्यनयोः सम्प्रसारणाच्च इति पूर्वरूपम् उ या ता अनन्तरम् उ इत्यत्र ऊकारस्य दीर्घः उ या ता अनन्तरं लङ् भूतकाले अतः लङ् लुङ् लृङ् एतेषां त्रयाणां भूतकाले अडागमः भवति अजादिधातूनाम् आडागमः भवति अतः अत्र वे इति धातुः वकारस्य सम्प्रसारणेन उकारः जातः अतः अजादित्वम् आगतम् अजादित्वात् अत्र आडागमः आ उ या ता आटश्च आडागमानन्तरं तत्र अचिपरतः आ उ इत्यनयोः वृद्धिः भवति आकार ऊकारयोः वृद्धौ औकारः औ या ता औ इदानीम् अत्रापि अयम् औकारः आकार ऊकारयोः वृद्ध्या औकारः आगतः न तु यकारनिमित्तकत्वेन नाम यकारादिप्रत्ययनिमित्तकः औकारः न भवति अतः अत्रापि औकारस्य आव् इति आदेशः न भवति औयता इत्येव रूपमेव भवति औयत ओयते ओयते इति लट् औयता इति लङ् एवं तत्र ज्ञातव्यम् किञ्चित् भवतां कष्टमेव भाति परन्तु तादृशसूत्राणाम् इदानीं भवद्भिः ज्ञातुं न शक्यते सूत्राणि ज्ञातुं न शक्यन्ते तथापि तत्र यकारादिप्रत्ययनिमित्तकत्वम् अस्ति वा न वा इति ज्ञापयितुम् एतत् सर्वम् उक्तं मया तत्र लव्यम् अवश्यलाव्यम् इत्यत्र यकारादिप्रत्ययनिमित्तकत्वात् ओकारस्य अवादेशः औकारस्य आवादेशः आगतः ओयते औयता इत्यत्र ओ याते इत्यत्र ओकारः यकारादिप्रत्ययनिमित्तकः न आ इति उपसर्गः अतः आकार ऊकारयोः गुणेन ओकारः आगतः एवमत्र औयता इत्यत्र आट् इति आगमः धातूनाम् अजादिधातूनाम् आडागमः भवति हलादिधातूनाम् अडागमः भवति अजादिधातूनाम् आडागमः भवति अतः अत्र आकार ऊकारयोः आटश्च इति वृद्धिः आगता आडागमकारणात् आटश्च इति वृद्धिः अतः औ इति जातः अतः अत्रापि अयम् औकारः यकारादिप्रत्ययनिमित्तकः न भवति अतः औकारस्य आवादेशः नागतः एवम्
इदानीं पश्यन्तु धातोः तन्निमित्तस्यैव धातोः तन्निमित्तस्य एव यादौ प्रत्यये परे धातोः एचः चेत् वान्तादेशः नाम धातोः एचः नाम धातुसम्बन्धिनः ये ओकारस्य औकारस्य च एचः इत्युक्तमपि तत्र वान्तादेशस्य स्थानिनौ ओकारः औकारः अतः तयोरेव ग्रहणम् अतः धातुसम्बन्धिनोः ओकार औकारयोः वान्तादेशः चेत् तर्हि तन्निमित्तस्यैव नाम यकारादिप्रत्ययनिमित्तस्य एकारस्य यकारादिप्रत्ययनिमित्तस्य ओकारस्य एवं यकारादिप्रत्ययनिमित्तस्य औकारस्य वान्तादेशौ स्तः न अन्यस्य नाम तथा यकारादिप्रत्ययनिमित्तकः यदि न भवति तादृश ओकारस्य औकारस्य वा वान्तादेशः न भवति इति तात्पर्यम् एवञ्च लव्यमित्यत्र लूधातोः या प्रत्ययः अतः अत्र यकारादिप्रत्ययं निमित्तीकृत्य लू इत्यत्र ऊकारस्य गुणः आगतः अतः अत्र विद्यमानः ओकारः यकारादिप्रत्ययनिमित्तः भवति अतः ओकारस्य अवादेशः आगतः लव्यमिति रूपं भवति अवश्यलाव्यम् इत्यत्रापि अवश्य लू धातोः या इति प्रत्ययः तत्र लू इत्यत्र ऊकारस्य वृद्धिः आगतः अतः लौ औकारः यकारादिप्रत्ययनिमित्तः अतः औकारस्य आवादेशे अवश्यलाव्यम् इति रूपं भवति तन्निमित्तस्यैव किम् अत्र सूत्रे धातोः तन्निमित्तस्य इत्युक्तम् तन्निमित्तस्य इत्यस्य प्रयोजनं किम् इति चेत् वदति ओयते औयता तदपि उक्तम् ओयते औयता ओयते इतः पूर्वम् उक्तं खलु तत्र आ प्लस् उ आकार ऊकारयोः गुणेन ओकारः आगतः अतः अयम् ओकारः यकारादिप्रत्ययनिमित्तः न तत्र धातुः वे धातुः अतः ओकारस्य धातुसम्बन्धित्वं वर्तते परन्तु यकारनिमित्तकत्वं नास्ति यकारादिप्रत्ययनिमित्तकत्वं नास्ति अतः ओकारस्य अवादेशः न आगतः औयता इत्यत्रापि आ उ यत अत्र उ इति धातु सम्बन्धि ऊकारः ततः पूर्वम् आडागमः आडागम अनन्तरम् आटस्य इति वृद्धिः आगतः अतः तत्र वृद्धेः नाम औकारस्य कारणम् आट् इति आडागमः न तु या इति प्रत्ययः अतः अत्र विद्यमानः औकारः यकारादिप्रत्ययनिमित्तकः न भवति अतः अत्रापि औकारस्य आवादेशः न भवति यदि एतत् सूत्रं न स्यात् तर्हि वान्तो हि प्रत्यय इति सूत्रेण अत्रापि ओकारस्य यकारादौ प्रत्यये अवादेशः औकारस्य यकारादौ प्रत्यये आवादेशश्च भवेताम् यदि एतत् सूत्रं न स्यात् तर्हि ओयते औयता इत्यत्रापि औ आव् इति एतौ आदेशौ भवतः तत् निवारणार्थम् एतत् सूत्रम् उक्तम् नाम नैवसूत्रस्य प्रयोजनम् एतत् अनन्तरं क्षय्यजय्यौ शक्यार्थे क्षय्यजय्य एतत् निपातनं क्रियते अत्र यान्तादेशनिपातनार्थमिदं यकारान्त आदेश निपातनं यकारान्त आदेशः पान्तो हि प्रत्यये ततः पूर्वं एचो एवायवः इति सूत्रेण एकारस्य अयादेशः ऐकारस्य आयादेशः द्वावेव यकारान्त आदेशौ
अत्र क्षय्य इति यकारान्त आदेश निपातनं कृतम्। एवं जय्य इति यकारान्त आदेश निपातनं कृतम्। निपातनं नाम किमिति चेत् साधारणतया प्रत्ययविधानं क्रियते। प्रत्यये अनन्तरम् इतरकार्याणि इतरसूत्रैः आगच्छन्ति। परन्तु निपातनसन्दर्भे सर्वमपि कार्याणि कृत्वा प्रयोगे यादृशरूपं वर्तते तादृशरूपं साक्षात् अत्र दर्शयति। तदेव निपातनं नाम निपातनं दृष्ट्वा तत्र कानि कार्याणि आगतानि इति अस्माभिः ऊह्यानि। यदा गणितशास्त्रे तत्र समाधानं दृष्ट्वा गणितस्य करणं यथा क्रियते नाम आन्सर् चूसि लेक्क चेयडं तथैव अत्रापि प्रयोगं यथा वर्तते तादृशप्रयोगरीत्या अत्र सूत्रे निपातनं क्रियते। तत् दृष्ट्वा अत्र धातुः कः, प्रत्ययः कः, आदेशः कः अथवा आगमः कः, एवं रीत्या ऊहः कर्तव्यः। तदेव निपातनं। शक्यार्थे शक्यं न कर्तुं शक्यं, शक्नोति यदस्माभिः कर्तुं कार्यं शक्यते तत् कार्यं शक्यं भवति। यत् कर्तुं न शक्यते तत् अशक्यं भवति। अत्र क्षिधातोः या इति प्रत्यये अनन्तरम् इकारस्य गुणे अयादेशे क्षय्या इति रूपं जातम्। क्षय्या इति रूपं शक्यार्थे एव भवति। यदि शक्यार्थं न भवति तदानीं क्षय्या इति रूपं न भवति। क्षेतुं शक्यं क्षय्यं, जेतुं शक्यं जेय्यं। क्षेतुं शक्यं, क्षेतु क्षिक्षये, क्षिक्षये नाशः। यत् द्रव्यं नष्टं भवितुं शक्यते तत् क्षय्यं। यत् जेतुं शक्यं तत् जेय्यम्। यत्किंचन यत्कश्चन विषयः भवति अथवा यत्किंचन कार्यं भवति तत् जेतुं शक्यते जेतुं शक्यते चेत् जेय्यं भवति। जेतुं योग्यं परन्तु न शक्यते अस्माकं तदानीं जेयं भवति। एवमेव यत् क्षेतुं शक्यं भवति तत् क्षय्यं भवति। यत् क्षेतुं योग्यमेव परन्तु अस्माकं तत् न शक्यते तदानीं क्षेयं भवति। अत्र पश्यन्तु क्षय्यमिति रूपं कथं जातमिति चेत् क्षि इति धातुः तस्मात् या इति प्रत्ययः। इतः पूर्वं यथा उक्तं तथैव अत्रापि या इति आर्धधातुकप्रत्ययः। तस्मिन् परे क्षि इत्यत्र इकारस्य गुणः आगतः, एकारस्य अयादेशः आगतः, क्षय्य इति रूपं जातं। क्षय्यं वान्तो हि प्रत्यये चेदन वकारान्त आदेशः एव उक्तः, यकारान्त आदेशः तत्र नोक्तः। अत्र यकारान्त आदेशं कृत्वा सूत्रे निपातनं कृतवान् क्षय्यम् इति रूपम्। यदि सामान्यतः उच्यते चेत् उभयत्रापि नाम शक्यार्थे अशक्यार्थेपि अयादेशः भवति। परन्तु अत्र निपातनात् किं ज्ञायते, शक्यार्थे एव क्षय्यमिति रूपम्,
यदि अशक्यं स्यात् तदानीं क्षेयमिति रूपम्। एवं जेतुं शक्यं जेय्यं, शक्यार्थे एव जेय्यमिति रूपम्। जेय्यमिति रूपं कथं भवति? जी जये इति धातुः। जी धातोः यत् प्रत्ययः, जी या अनन्तरं गुणः, जे या एकारस्य अयादेशः, जेय्या सुप् जेय्यम्। जेय्यं नाम जेतुं शक्यते, यत् अस्माभिः जेतुं शक्यते तत् जेय्यं भवति। इन्द्रियजयः भवति। यदि इन्द्रियजयः अस्माभिः जेतुं शक्यते चेत् जेय्यं भवति, यदि न शक्यते जेय्यं भवति। जेतुं योग्यमेव परन्तु न शक्यते। तत्र प्रत्युदाहरणं पश्यन्तु, तदानीं स्पष्टतया ज्ञायते। शक्यार्थे किं? क्षेतुं योग्यं क्षेयं पापम्। अस्माभिः पापं क्रियते परन्तु पापस्य नाशः अस्माकं हस्ते नास्ति। पापं तु अस्माकं हस्ते अस्ति, वयं पापं कर्तुं शक्नुमः परन्तु पापनाशं कर्तुं न शक्नुमः। अतः क्षेतुं योग्यमेव। यदि पापनाशः भवति तदानीं सम्यगेव भवति, कष्टं न भवति, दुःखं न भवति। परन्तु पापस्य नाशः अस्माकम् अधीने नास्ति, परन्तु क्षयणस्य योग्यता वर्तते। अतः क्षेतुं योग्यं क्षेयं पापम्। अत्रापि क्षिधातोः यत् प्रत्ययः एव, एवं गुणः आगतः क्षेया। शक्यं न भवति, अतः अयादेशः नागतः, क्षेयम्। यदि शक्यं स्यात् क्षेयम्। एवमेव जेयं मनः, मनः इन्द्रियं। मनः जेतुं योग्यमेव। मनोजेयः जितेन्द्रियः यदि स्यात् तर्हि समीचीनमेव, परन्तु मनः जेतुं न शक्यते अस्माभिः। अतः जेयं मनः नाम जेतुं योग्यं जेयं मनः इत्यर्थः। मनोजयः आवश्यकः एव, परन्तु तत् कर्तुं वयं न शक्नुमः। अस्माभिः मनोजयः सुलभतया लब्धुं न शक्यते। अतः जेतुं योग्यं मनः परन्तु न शक्यते, अतः जेयं मनः इत्युक्तम्। अत्रापि जी धातुः यत् प्रत्ययः, जी इत्यत्र इकारस्य गुणः, जे या जेयम्। क्षेयं जेयं, शक्यार्थे क्षय्यं जेय्यम्। अनन्तरं क्रय्यस्तदर्थे, तदर्थे तस्मै प्रकृत्यर्थाय इदं तदर्थं। प्रकृति अत्र क्री धातुः, क्री धातोः डुक्री द्रव्य विनिमये इति। अतः क्री धातोः क्रयणम् इत्यर्थः। प्रकृत्यर्थे नाम क्रयणार्थे। क्रयणार्थं यद् वस्तु भवति तत् क्रय्यः। तस्मै प्रकृत्यर्थाय इदं तदर्थं। तस्मै नाम प्रकृत्यर्थाय। प्रकृत्यर्थाय प्रकृतिः क्री धातुः, तस्य अर्थः क्रयणम्। अतः क्रयणार्थं यत् वर्तते तत् तदर्थम्। अतः तदर्थे उच्यमाने क्रय्यः इति रूपं भवति। क्रेतारः क्रीणीयुः इति बुद्ध्या आपणे प्रसारितं क्रय्यं क्रेयमन्यत्। तत्र वयं कुत्रचित् गच्छामः, तत्र केवलं प्रदर्शनार्थं
कानिचन वस्तूनि भवन्ति क्रेतुं योग्यमेव परन्तु ते क्रयणार्थं न स्थापितानि केवलं दर्शनार्थमेव स्थापितानि अन्ते आपणे अन्ततः क्रयणार्थक वस्तूनि भवन्ति तानि तत्र प्रदर्श्यन्ते तानि क्रयणार्थं स्थापितानि पुरतः केवलं क्रयणयोग्यानि वस्तूनि प्रदर्श्यन्ते नाम प्रदर्शनार्थमेव तत् न विक्रीयते మనం బజార్లో షాపుకి వెళ్ళామనుకోండి కొన్ని షాపుల్లో షోకేసులో పెడతారు షోకేస్ అని అందుకే పేరు వచ్చింది షోకేసులో పెట్టిన అమ్మరు ఊరికే అది కట్టుకుంటే అట్లా ఉంటారు ఆ చీర కట్టుకుంటే అలా ఉంటారు లేకపోతే ఆ బొమ్మ కొనుక్కుంటే అలా ఉంటారు ఆ కారు కొనుక్కుంటే అలాగా చూపిస్తారు ఆ చూపించడం అంచేతే షోకేస్ అన్నారు కేవలం చూపిస్తారు అలా ఉంటుందని అది అమ్మరు కానీ అటువంటివి లోపల ఉంటాయి సరుకులు అవి అమ్ముతారు అంటే అమ్మదగినవే కానీ అవి అమ్మరు అమ్మడానికి పెట్టినవి వేరు అమ్మదగినవే కానీ అమ్మనటువంటివి వేరు ఈ రెండింటికి తేడా చూడండి అక్కడక్కడ స్థలాల దగ్గర ఈ భూమి అమ్మబడదు ఈ స్థలం అమ్మబడదు అని పెడతాడు వాడు అంటే అమ్మడానికి యోగ్యమైనదే కానీ ఆయన అమ్మడు లేదా కొన్ని చోట్ల చూడండి ఈ స్థలం అమ్మబడును అని పెడతారు అంటే రెండు అమ్మడానికి యోగ్యమైనవే కానీ ఒక ఆయన అమ్ముదాం అనుకుని అక్కడ పెట్టాడు ఒక ఆయన అమ్మనని చెప్తున్నాడు అమ్మదగినది అయినా అమ్మను అని చెప్పిందేమో క్రేయం అమ్మదగినది అమ్ముతాను అని చెప్పిందే అక్కడ పెట్టినటువంటిదేమో క్రయం దానికి దీనికి తేడా అది క్రేతారః క్రీణీయుః ఇతి బుద్ధ్యా ఆపణే ప్రసారితం క్రయం అది కొనుక్కునేవాడు కొనుక్కోండి అనే ఉద్దేశంతో కొట్లో పరచబడినటువంటివి ఆ వస్తువుని క్రయం అని అంటారు క్రేయం అన్యత్ మరొకటి క్రేయం క్రయణార్హం అంటే అమ్మటానికి తగినదే లేదా కొనటానికి తగినదే క్రేతార్హ అంటే కొనేవాళ్ళు అంటాం కదా అంచేత కొనేవాళ్ళు కొనుక్కోండి అని పరచబడినదేమో క్రయం కానీ కొనడానికి యోగ్యమే కానీ అది వాళ్ళు అమ్మట్లేదు అది క్రేయం క్రయణ అర్హం అంటే కొనడానికి యోగ్యమైందే కానీ అది అమ్మట్లేదు కాబట్టి క్రేయం అన్నమాట క్రయ విక్రయ అంటాం మనం శబ్దాలు ప్రయోగించినప్పుడు క్రయణం అంటే కొనడం విక్రయణం అంటే అమ్మడం అని అర్థం చెప్తున్నాము అంచేత క్రేతారః క్రీణీయుః ఇతి బుద్ధ్యా ఆపణే ప్రసారితం క్రయం క్రేయం అనియతు క్రేయం నామ క్రయణార్హం అంటే కొనడానికి యోగ్యమే కానీ ఆయన అమ్మట్లేదు మరి అది సరే ఇక్కడితోటి ఆపుదాం ఇంకా చెబుదాం అనుకున్నాను కానీ పోనండి ఏమైనా సందేహాలు ఉన్నాయా ఎవరికైనా